ये नहीं दिखाई देगा उसमें। अभी कोई नहीं जुड़ने बोले नहीं, अभी जुड़ने दी। हाँ बोल दो मैं अपना बोल। जुड़ा हुआ यहाँ आ जाएगा संकेत। आगमिष्यति। गंगा तरंगरमणीयजटाकलापं गौरी निरंतर विभूषितवाम भागम नारायण प्रियमनंगमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। संस्कृता मे भवेद्वाणी संस्कृतं मे भवेन्मनः संस्कृतो मे भवेत् कायः संस्कृतं मम जीवनम्। विना वेदं विना गीतां विना रामायणीं कथां विना कविं कालिदासं भारतं भारतं नहि। जानाति विविधा भाषा जानाति विविधा कलाः आत्मानं नैव जानाति यो न जानाति संस्कृतं। सर्वेभ्यः संस्कृत सेवकेभ्यः संस्कृत प्रचारकेभ्यः सादरं नमो नमः। अहम हरिप्रसाद अधिकारी वाराणसीयः संपूर्णानंद संस्कृत विश्वविद्यालय सेवारतः चातुर्वेद संस्कृत प्रचार संस्थानस्य अध्यक्ष दायित्वयुक्तः इदानीं भवतां सर्वेषां स्वागतं कुर्वन् संस्कृत दिवसोपलक्ष्ये समायोजितायां व्याख्यान श्रृंखलायाम् अद्य किंचित् वक्तुम् इच्छामि। मान्याः बहुभिः विद्वद्भिः अस्मिन् क्रमे व्याख्यानानि कृतानि। तेषां सर्वेषां विदुषां व्याख्यानानि प्रायः अस्माभिः श्रुतिगोचरीकृतानि श्रुतानि वा। तत्र बहूनि तथ्यानि तैः विद्वद्भिः प्रकाशितानि। प्रायः तानि एव तथ्यानि अस्माभिरपि कानिचन अत्र प्रस्तुष्यन्ते। केचन नवीनाः विषयाः अपि मन्ये आगन्तुम् अर्हन्ति। मान्याः वयं संस्कृतसमुपासकाः। संस्कृतं नाम न केवलम् एका भाषा अपितु इयं संस्कृतिर्वर्तते। संस्कृतिः संस्कृताश्रिता वर्तते। अस्माकं सर्वेषां भारतीयानां सनातनपथपथिकानां विश्वबद्धुत्तकल्याण कर्तुं समुद्यतानां कृते संस्कृतभाषेयं जीवनसर्वस्व भूता वर्तते। संस्कृतं विना अस्माभिः वसुधैव कुटुम्बकम् इति भावनायाः परिपोषणं कर्तुं न शक्यते। नैव शक्यते, कदापि चिन्तयितुम् अपि न शक्यते। यतोहि सौभाग्यात् अस्माकं जन्म भारते वर्षे भरतखण्डे संजातं विद्यते। तत्रापि भगवतः कृपया वयं संस्कृतसेवायां संलग्नाः स्मः। यद्यपि जगति तले अनेकाः भाषाः विलसन्ति, व्यवहारस्तु कयापि भाषया कर्तुं शक्यते, परन्तु संस्कृतं न केवलं सामान्या भाषा। संस्कृताध्ययन समकालमेव मनसि काचन विलक्षण भावना समुदेति, कश्चन अलौकिकः विचारः समुदेति। यथा वयं पठामः अजरामरवत् प्राग्यो विद्यामर्थं च चिन्तयेत्
गृहीत इव केशेषु मृत्युना धर्ममाचरेत्। प्रारंभिके काले अस्माभिः एतत् पद्यं पठ्यते। प्रारंभिके काले बालकेभ्यः बालिकाभ्यश्च रघुवंशम् अस्माभिः पाठ्यते। रघुवंशे प्रप्रथमं पद्यं वर्तते वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। तर्हि एवं विधः गभीरः विचारः प्रारम्भिके काले संस्कृतभाषायां समायाति। संस्कृताध्ययने तत्र ये विषयाः अन्यशास्त्राध्येतारः धेतृभिः तत्र MA कक्षायाम् आचार्यकक्षायां तत्र स्नातकोत्तरकक्षायां वा लभ्यन्ते ते विषयाः अस्माकं प्रारम्भे आयान्ति। एवं रीत्या संस्कृतभाषायाः अध्ययनेन अस्माकं तत्र प्रतिभाविकासः ज्ञानविकासः प्रारम्भिककालात् एव सञ्जायते। बहवः विषयाः भवन्ति अस्मिन् विषये किं किं ब्रूमः। यत्र हि भाषादृष्ट्या यदि अस्माभिः विचार्येत तदा भारतवर्षस्य प्रायः सर्वा एव भाषाः संस्कृतभाषया सम्बद्धाः वर्तन्ते। साक्षात् वा परम्परया वा कापि एतादृशी भाषा नास्ति यस्या भाषायाः तत्र संस्कृतभाषया सह सम्बन्धो न भवेत्। तत्र कैश्चित् गवेषकैः एवमपि गवेषितं विद्यते। तत्र अस्माकं सुहृद् आसीत् नेपालराष्ट्रे काष्ठमण्डपनगरे शब्दसंदोहः नामकः कश्चन ग्रन्थः तेन स्वर्गतेन दौर्भाग्यात् स्वर्गतेन जनार्दन महोदयेन प्रकाशितः शब्दसंदोहः। तत्र तेन साधितं यत् विश्वस्य याः काः अपि भाषाः सन्ति तासां सर्वासाम् एव भाषाणां संस्कृतभाषया सह सम्बन्धः वर्तते। तत्र पुस्तके सप्रमाणं तत्र साधितं वर्तते। एतत् केवलं कपोलकल्पना नास्ति, स्वमनसा अस्माभिः नोच्यते। ग्रन्थः अस्माकं पार्श्वे वर्तते। फ्रेञ्च भाषा भवेत्, आङ्ग्लभाषा भवेत्, अस्माकम् उर्दू भाषा भवेत्, कापि भाषा भवेत्, संस्कृतभाषया सह सम्बन्धः वर्तते। मूलं संस्कृतमेव। संस्कृतस्य प्रायः 2000 कल्पा धातवः सन्ति। अस्माभिः केवलं स्वल्पधातूनामेव प्रयोगाः विधीयन्ते। प्रायः 50-100 वा धातवः अस्माभिः प्रयुज्यन्ते। अन्ये धातवः कुत्र गताः? ते धातवः सर्वदेशेषु गताः सन्ति। अफ्रीका देशे सन्ति, आङ्ग्लदेशे सन्ति। तैः धातुभिः शब्द निष्पादनं क्रियते। एवं रीत्या संस्कृतं विना कस्यापि भाषायाः पूर्णज्ञानं न सम्भवति इति अस्माकं दृढीयान् विश्वासः वर्तते। बहुभिः विद्वद्भिः एवं प्रतिपादितमपि विद्यते। एवं च इदानीं तु विज्ञानकालः वर्तते। बहवः विषयाः नवीनरीत्या अन्तर्जालमाध्यमेन यत्र तत्र प्रसरन्ति प्रसार्यन्ते च। परन्तु प्राचीनकाले 5,000 वर्ष पूर्वकाले यदा किमपि नासीत् अन्यत् साधनं विज्ञानस्य तदा जन्मापि नासीत्, वैज्ञानिकानां जन्म नासीत् ये आधुनिकवैज्ञानिकानां। तदानीं संस्कृतभाषया भारतदेशोऽयम् एकता सूत्रे समाबद्धः वर्तते। विचारयन्तु भवन्तः। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु इति शिक्षयति संस्कृतभाषा। एतत् इदानीं न शिक्षितं। पुराकाले कश्मीरात् कन्याकुमारीं यावत् इदानीं भगवतः कृपया कश्मीरसमस्यायाः समाधानं सञ्जातं वर्तते। कश्मीरे या विदुषां परम्परा विद्यते, यदि तस्य अनुशीलनम् अस्माभिः क्रियते तदेव पर्याप्तं प्रमाणं। यदि अन्ताराष्ट्रीय न्यायालयेपि प्रस्तुष्यते, तत्र ग्रन्थाः प्रकाशिताः सन्ति,
लाल बहादुर संस्कृत विद्यापीठत एव कश्मीर विदुषां तत्र संस्कृत साधना विषये ग्रन्थः प्रकाशितः आसीत्। इदानीं तत्र किं दुर्लभरूपेण कुत्रचित् ग्रन्थः प्राप्यते। तर्हि तत्र यदि अस्माभिः दृश्यते तर्हि लम्बायमाना विदुषां परंपरा तत्र कश्मीरदेशे आसीत्। व्रतबन्धकाले अस्माभिरपि तत्र भूटानदेशे ग्रामे व्रतबन्धसंस्कारः अस्माकं सञ्जातः। तत्र अस्माभिः श्रुतं देशान्तरप्रकरणं तदा आयाति तत्र पिता बोधयति दुर्गमः कश्मीरो देशः दुर्गमश्च हिमालयः दुर्गमा गुरुसेवा च देश देशे च दुर्गमम् सर्वत्र दुर्गमता वर्तते अतः हे बटो त्वया न गन्तव्यम् इति तत्र कश्चन संवादः। तर्हि कश्मीरस्य चर्चा तत्र वर्तते। कन्याकुमारीं यावत् गंगा गोमति गोपतिर्गणपति गोविंद गोवर्धनो गीता गोमय गोरजो गिरिसुता गंगाधरो गौतम गंगा सिंधु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरयू महेंद्रतनया चर्मणवती वेदिका क्षिप्रा व्यत्रवती महासुर नदी ख्याता च या गंडकी पूर्णा पूर्ण जलै समुद्र सहिता कुर्वन्तु नो मंगलम। तर्हि एताः नद्यः काश्चन नद्यः दक्षिण भारते सन्ति काश्चन उत्तर भारते सन्ति। तदानीं तस्मिन् काले यदा सुरंगनिर्माणं जातं स्यात् यातायात व्यवस्थापि एवं विधा नासीत्। कथं तत्र अस्माकं महर्षिभिः ऋषिभिः विचारे एवं कृतं। राज्य शासन व्यवस्थापि पृथक पृथक आसीत्। राजानः आसन्। काशी राज्यम् आसीत् कश्मीर राज्यम् आसीत् बंग राज्यम् आसीत् पाटलिपुत्रम् आसीत् 16 महाजनपदा आसन्। तर्हि पृथक पृथक राज्येषु स्थित्वापि महाराष्ट्रे पृथक राज्यम् अनेकानि राज्यानि आसन् तथापि अनेकतायाम् अपि एकता केन माध्यमेन आसीत् अस्माकं संस्कृत भाषा माध्यमेन अस्माकं वेद माध्यमेन अस्माकं महाभारतम् अस्माकं पुराणानि अस्माकं स्मृतयः याः सन्ति यानि शास्त्राणि सन्ति तानि सर्वाणि शास्त्राणि तत्र भारतम् एकता सूत्रे बध्नन्ति इति निश्चप्रशं वक्तुं शक्यते। इदानीमेव अस्माकं श्रावणी उपाकर्म पद्धति संजाता। अस्माभिः स्नानकाले महासंकल्पः क्रियते। महासंकल्पस्य परिकल्पनम् अपि अतीव प्राचीनतमं वर्तते। बाल्यकालादेव वयं शृणुमः अस्माकं पितृभिरपि तत्कृतं प्रपितामहैरपि तत्कृतं गुरुभिरपि तत्कृतम् अनादिकालात् प्रचलति। तत्र हेमाद्रिसंकल्पः वर्तते तत्र किं किम् उल्लिखितं वर्तते। तर्हि पृथक राज्येषु सत्स्वपि एवं विधा एकता संस्कृत भाषया कथं संस्थापिता इति आश्चर्यविषयः वर्तते। तत्र नेपालस्यापि नाम वर्तते। अनेकेषां तत्र राज्याणां तत्र नामानि वर्तन्ते तत्र भेदः एव नास्ति। तर्हि यदि भारतस्य एकता अखण्डता अस्माभिः काम्यते अस्माभिः तु यदा कदा एवमपि उच्यते यद्यपि राजनीतिः अस्माकं भारतम् एकता सूत्रे बध्नातीव प्रतिभाति। साम्प्रतं राजनीत्यापि एवं क्रियते। सर्वत्र सर्वशासन स्थापनं वर्तते। रेलयानानि यान्ति आयान्ति एकता इदानीमपि दृश्यते। परन्तु तदानीं मणिपुरराज्ये मंत्रोच्चारः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः तत्रापि प्रचलति। अग्रे गच्छन्तु बर्मराज्ये सनातनपरम्परानुयायिनः सन्ति बौद्धाः अपि सन्ति। सिक्किमराज्ये तत्र चीन समीपे अहम् एकदा संस्कृत महाविद्यालये तत्र गतवान्। तत्र श्रुतं महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः आचार्य वासुदेव शास्त्री विरचितं स्वागत गीतं तत्र श्रुतं। तर्हि एवं रूपेण
यदि भारतस्य एकतायाः अखण्डतायाः वार्ता केनापि क्रियते करिष्यते च भविष्यति काले तेन अवश्यमेव संस्कृताश्रयणं करणीयं नान्यः पन्था विद्यते अयनाय वसुधैव कुटुम्बकम्। इदानीम् आङ्ग्लभाषायां श्रूयते ह्यूमिनिटी इज एबव ऑफ ऑल नेशंस। ह्यूमिनिटी समागता वर्तते, राष्ट्रसंघः स्थापितः वर्तते, परन्तु विश्वं भवत्येकनीडं वसुधैव कुटुम्बकम् ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृधः कस्यचित् धनम्। इदानीम् उक्तं नास्ति, इदानीं तु अस्माकं चतुरबुद्धि वर्तते जनानां। तदानीन्तनानां जनानां तु एवं विधा चतुरबुद्धि नासीत्, स्वाभाविकी बुद्धि आसीत्। तदानीं तैः संस्कृतभाषा माध्यमेनैव देशसंरक्षणं, राष्ट्रसंरक्षणं, विश्वसंरक्षणं, सर्वजनसंरक्षणं कृतं, मानवतायाः परिपोषणं कृतं, सर्वभूतदयायाः तत्र भावना संस्थापिता, आत्मनः प्रतिकूलानि परेषां न समाचरेत् इति सन्देशः संस्कृतभाषा माध्यमेन प्रदत्तः। तर्हि एकः पक्षस्तु अयं सञ्जातः यत् राष्ट्रस्य एकतायाः अखण्डतायाश्च विषये संस्कृतज्ञानं परमावश्यकं वर्तते। पूर्वं मया सूचितं भाषाज्ञानविषये। भाषाज्ञानं विना न कोऽपि मनुष्यः वस्तुतः मनुष्यो भवितुम् अर्हति। कस्यापि भाषायाः ज्ञानम् आवश्यकं, ग्रन्थानाम् अध्ययनम् आवश्यकं, तत्त्वज्ञानम् आवश्यकं। तर्हि हिंदी भाषायाः कस्यापि भारतीय भाषायाः यदि पूर्णं ज्ञानं कर्तुम् इष्यते तदा संस्कृतस्य समाश्रयणं करणीयम् एव। आचार्य द्विवेदी महोदयानाम् एकं पद्यं स्मरामि संस्कृतगौरवगानतः। सिंधी, हिंदी या आसामी, उड़िया या पंजाबी हो, बंगाली, गुरुमुखी, मराठी, पाली या गोरखाली हो, संस्कृत से ही मिला सभी को गौरव आज महान है। संस्कृत से ही ये सब पाती अब भी जीवन दान है। सत्यम उक्तम। जिस भाषा की ऋषि मुनियों ने भागीरथी बहाई, जिस निधि की रक्षा में अपनी सारी आयु बिताई, उनके कुल की ही यह देखो कैसी करुण कहानी, जहाँ सिंधु था आज वहीं पर नहीं बिंदु भर पानी। एक बार भी तो दोहरा दो अब भी वह इतिहास, फिर से इस उजड़े मधुबन में लहराए मधुमास। कंठ कंठ से साम गान का तान मधुर फिर फूटे, अब से ऋषिकुल में सुरवाणी का मृदु तार न टूटे, का मृदु तार न टूटे। तर्हि मित्राणि, वयं सौभाग्यात् तत्र संस्कृत सेवायां समागताः। संस्कृत सेवां कुर्वतः अस्य जनस्यापि प्रायः 40 वर्षाणि व्यतीतानि वर्तन्ते। स्वार्थं विनैव कः किं वदिष्यति, किं दास्यति, कः पुरस्करिष्यति इति चिन्तां विहाय अस्माभिः तत्र छात्राणाम् अध्यापनम् आरब्धं। छात्रकाले एव इदानीमपि प्रचलत् अस्ति तत् कार्यं। गृहे भगवतः कृपया प्रायः 10, 12, 15 छात्राः समायान्ति प्रत्यहम्। इदानीम् अहं प्रायः तत्र गणनां करोमि, तत्र 20,000 संख्यातः अपि अधिका संख्या तत्र जाता। ये अत्र आगत्य शिक्षां प्राप्य देश विदेशेषु ते गताः सन्ति। सर्वे उत्साह संपन्नाः सन्ति। अमेरिका देशे, ऑस्ट्रेलिया देशे, लंदन देशे, अन्यत्रापि नेपाल, भूटान, भारतस्य तो चर्चा एव नास्ति। तत्र तु यत्र यत्र अस्माभिः यत्रापि गम्यते तत्रैव संस्कृतसेवारताः अस्माकं मित्राणि, छात्राः, शिष्याः, बान्धवाः लभ्यन्ते एव एषु त्रिषु देशेषु। अन्यत्रापि वैदेशिकेष्वपि देशेषु, विदेशेष्वपि अस्माभिः दृश्यते। तर्हि अस्माभिः फलासां विहाय, फलाशा नैव कृता, एतत् कार्यं कृतम् आसीत्, परन्तु इदानीं स्वतः फलं लभ्यते, स्वतः आत्मसन्तुष्टि जायते। परन्तु अस्माकं दुर्भाग्यस्य विषयः अपि वर्तते। यद्यपि संख्यादृष्ट्या
संस्कृत समुपासकानाम् अस्माकं तत्र महद्बलं दृश्यते। संख्या दृष्ट्या तु लक्षाधिकाः कोटिशो जना अपि भवेयुः सम्पूर्णे भारते वर्षे ये संस्कृत नाम्ना जीवन्ति, संस्कृत नाम्ना व्यापारं कुर्वन्ति, अध्ययनं कुर्वन्ति, संस्कृत नाम्ना प्रमाणपत्राणि अर्जयन्ति, संस्कृत नाम्ना सेवां लभन्ते। संख्या बृहती वर्तते, परन्तु वस्तुतः संस्कृतस्य समाश्रयणं, संस्कृतस्य सम्भाषणं, संस्कृतशास्त्रे स्थितानाम् आदर्शानां स्वयं पालनं, शिक्षणं समाजे एतत् सर्वैः न कर्तुं शक्यते न च क्रियते। परन्तु केचन सन्ति स्वनामधन्याः इदानीमपि भारते वर्षे बहवः, देहल्यामपि दक्षिणभारतेऽपि उत्तरेऽपि बहवः सन्ति येषां सत्प्रयत्नेन, येषां तपसा, येषां निष्ठया, येषां दृढविश्वासेन संस्कृतम् इदानीमपि जीवति। सर्वकारस्य संस्कृतविषये या दृष्टिः वर्तते एतत् सर्वैः ज्ञायते एव। यतोहि विद्यालयाः चलन्तु येन केनापि प्रकारेण। यदि विद्यालयाः तत्र अवरुध्यन्ते, पिधानं विधीयते, तदा विरोधः भविष्यति। तर्हि एतेषामपि जीवनं चलेत्, किमपि देयं। यदि कृत्वा तत्र अन्यमनस्कतया शासनम् अस्मभ्यं किमपि प्रयच्छति, तत्र दृष्टिः नास्ति। यतोहि सर्वम् इदानीं शासनाधीनं जायते, लोकप्रवृत्तिः अपि तथैव जायते। अस्यामपि परिस्थितौ वयं कार्यं कुर्वन्तः स्मः। यत्किमपि इदानीमपि वर्तते तद् बहु अस्ति इति मम दृढीयान् विश्वासः वर्तते। अन्यच्च तथ्यमेकं वक्तुमिच्छामि। यदा आङ्ग्लाः भारतवर्षम् आगताः, भारतवर्षोपरि तेषाम् अधिकारः सञ्जातः, अत्र शासनं प्रचलत् आसीत्। तदानीं ते अचिन्तयन्, यतोहि ते चिन्तकाः भवन्ति इति सत्यमस्ति। ते पश्यन्ति स्म यद् कुम्भमेलापके कोटिशो जनाः निमन्त्रणं विनैव समायान्ति। बहुषु पर्वसु जना एकत्रिता भवन्ति, कोऽपि निमन्त्रणमपि न ददाति, व्ययादिकमपि आवश्यकं न भवति। पञ्चाङ्गं दृष्ट्वा कश्चन पण्डितः एतान् आदिशति, निर्दिशति, तत्र लिखितं वर्तते। तद् दृष्ट्वैव ग्रहणवेलायां तत्र सम्मर्दः जायते। एतत् भारतवर्षं कथं प्रचलति, किञ्च रहस्यमस्य वर्तते। शासनं तु अत्र किमपि न करोति। इदानीं शासनं किञ्चित् किञ्चित् करोति, पूर्वं तु स्वतः समुद्भूतं भवति सर्वं, भवति स्म सर्वं। तर्हि तैः विचारितं, तत्र गुप्तचरमाध्यमेन ज्ञातं यत् अस्य भारतस्य सञ्चालनं संस्कृतेन विधीयते, संस्कृतशास्त्रैः विधीयते, ज्योतिषशास्त्रेण विधीयते, अत्रत्यैः पण्डितैः सञ्चालनं समाजस्य विधीयते संस्कृतमाध्यमेन इति आङ्ग्लानाम् अध्ययनस्य निष्कर्षः आसीत्। तदा तैः विचारितम् अस्माभिरपि संस्कृतं ज्ञातव्यम्। तर्हि तैः प्रयत्नाः कृताः। भवन्तः सर्वे जानन्ति, अस्माभिः हिंदी भाषायां पठितम् आसीत्, सर विलियम जोन्स ने कैसे संस्कृत सीखी। संस्कृत शिक्षणे तस्य महती कठिनता जाता, काठिन्यं जातं, कोऽपि न अध्यापयति स्म। यथा तथा तेन मुम्बय्यां कस्माच्चित् वैद्यात् संस्कृतस्य ज्ञानं कृतम्। संस्कृत विश्वविद्यालयः काश्यां महाविद्यालयरूपेण पूर्वं स्थापितः। यतोहि एतद् विद्यालयमाध्यमेन अस्माभिरपि संस्कृतं ज्ञातव्यं। संस्कृतं ज्ञात्वा भारतवर्षे कथं शासनम् अस्माभिः करणीयम्, एतेषां शास्त्रेषु दोषान् समुद्भाव्य एतेषां जनानां स्वशास्त्रं प्रति तत्र अश्रद्धा भावः
अस्माभिः जागरणीयः इति तेषां दृष्टिरासीत्। एतत् सर्वं तु इदानीं गूगलादिमाध्यमेन सर्वं प्रकटीभूतं वर्तते। मैकाले महोदयः किम् इच्छति स्म, तेन सर्वेक्षणं कृत्वा भारतवर्षस्य भ्रमणं कृत्वा पुनः इंग्लैंड देशे गत्वा सभायां किम् उक्तम् इति स्पष्टम् अस्ति। तेन उक्तं तत्र गत्वा सर्वम् अध्ययनं कृत्वा भारतवर्षस्य यत् भारतवर्षोपरि वयम् अधिकदिनानि यावत् स्थातुं न शक्ष्यामः। नहीं, स्थिति एतादृशी वर्तते। तत्र तु असत्यम् अपि कोऽपि न वदति। अतिथि सेवा परायणाः सर्वे सन्ति। स्वधर्मं प्रति स्वसंस्कृतिं प्रति सर्वे श्रद्धावन्तः सन्ति। तेषां तु